सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवत महापुराणं முதல் ஸ்கந்தம் 5வது அத்தியாயம். நாரதர் தனது முற்பிறவியை கூறுதல். சூத உவாச்ச அததம் சுகமாசீன உபாசீனம் ப்ருஹஸ்ரவாः देवर्षिः प्राग विप्रर्षिं वीणापानिः स्मयन् इव. नारद उवाच पाराशर्यमगाभाग भवतः कच्चिदात्मना परितुष्यति शारीर आत्मा मानस एव वा जिज्ञासितं सुसम्पन्नम् अपि ते महदद्भुतं कृतवान् भारतं यस्त्वं सर्वार्थपरिबृंहितं जिज्ञासितम् अधीतं च यत्तद्ब्रह्म सनातनम् अतापि चोषस्यात्मानं कृतार्थ इव प्रभो. व्यास उवाच अस्येव मे सर्वम् इदं त्वयोक्तं तथापि नात्मा परितुष्यते मे तन्मूलमव्यक्तम् अगाधबोधं पृच्छामहि त्वात्मभवात्मभूतम्. स वै भवान् वेद समस्तगुह्यम् उपासितो यत्पुरुषः पुराणः परावरेषु मनसैव विश्वं सृजत्यवत्यत्ति गुणैरसङ्गः. त्वं पर्यटन्नर्क इव त्रिलोकीम् अन्तश्चरो वायुरिवात्मसाक्षी परावरे ब्रह्मणि धर्मतो व्रतैः स्नातस्य मे न्यूनमलं विचक्ष्व. श्रीनारद उवाच भवतानुदितप्रायं यशो भगवतोऽमलं येनैवासौ न तुष्येत मन्ये तद्दर्शनं किलं. यथा धर्मादयश्चार्था मुनिवर्यानुकीर्तिताः न तथा वासुदेवस्य महिमा हि अनुवर्णितः. न यद्वचश्चित्रपदं हरेर्यशो जगत्पवित्रं प्रगृणीत करिचित् तद्वायसं तीर्थं उशन्ति मानसा न यत्र हंसान् निरमन्त्युशिक्षयाः. तद्वाग्विसर्गो जनतागविप्लवो यस्मिन् प्रतिश्लोकमबद्धवद्यपि नामान्यनन्तस्य यशोऽङ्कितानि यत् शृण्वन्ति गायन्ति गृह्णन्ति साधवः. नैष्कर्म्यमप्यच्युतभाववर्जितं न शोभते ज्ञानमलं निरञ्जनं कुतः पुनः शश्वदभद्रम् ईश्वरै न कचार्पितं कर्म यदप्यकारणम्. अतो महाभाग भवान् अमोघदृक् शुचिश्रवा सत्यरतो धृतव्रतः उरुक्रमस्याखिल बन्धमुक्तये समाधिनानुस्मर तद्विचेष्टितं. ततोऽन्यथा किञ्चन यद्विवक्षतः पृथग्दृशस्तत्कृतरूपनामभिः न कुत्रचित् क्वापि चतुस्थिता मदिः लभेदवाताहतनौरिवास्पदं जुगुप्सितं धर्मकृतेऽनुशासतः स्वभावरक्तस्य महान् व्यतिक्रमः यद्वाक्यतो धर्म इति तरस्थितो न मन्यते तस्य निवारणं जनः. विचक्षणोऽस्यार्हति वेदितुं विभोः अनन्तपारस्य निवृत्तितः सुखं प्रवर्तमानस्य गुणैरनात्मनः. ततो भवान् दर्शचेष्टितं विभोः त्यक्त्वा स्वधर्मं चरणाम्बुजं हरेः भजन्नपक्वोतपतेत्. ततो यदि यत्र क्व वा भद्रमभूतमुष्य किं
को वार्ताप्तो अभजतां स्वधर्मतः तस्यैव हेतोः प्रयतेत कोविदो न लभ्यते यद्भ्रमतां वुपर्यदः तल्लभ्यते दुःखवदन्यतः सुखं कालेन सर्वत्र गभीररंहसा न वै जनो जातु कथञ्चनाव्रजेत् मुकुन्दसेव्यन्यवदङ्गसंसृतिं स्मरन् मुकुन्दाङ्घर्युपगूहनं पुनः विहातुमिच्छेन रसग्रहो यतः इदं हि विश्वं भगवान्निवेतरो यतो जगत्स्थाननिरोधसम्भवाः तद्धि स्वयं वेद भवांस्तथापि वै प्रादेशमात्रं भवतः प्रदर्शितं त्वमात्मनात्मानमवेह्यमोहदृक् परस्य पुंसः परमात्मनः कलाम् अजं प्रजातं जगतः शिवाय तन् महानुभावाभ्युदयोदिगण्यताम् इतं हि पुंसस्तपसः श्रुतस्य वा स्विष्टस्य सुप्तस्य च बुद्धिदत्तयोः अविच्युतोऽर्थः कविभिर्निरूपितो यदुत्तमश्लोकगुणानुवर्णनम् अहं पुरातीतभवे भवं मुने दास्यास्तु कस्याश्चन वेदवादिनां निरूपितो बालक एव योगिनां शुश्रूषणे प्रावृषि निर्विवीक्षतां ते मय्यपेता किल चापलेर्भके धान्ते धृतक्रीडनके अनुवर्तिनी चक्रुः कृपां यद्यपि तुल्यदर्शनाः शुश्रूषमाणे मुनयोऽल्पभाषिणी उच्छिष्टलेपान् अनुमोदितो द्विजैः सकृत्स्म भुञ्जे तदपास्तकिल्बिषः एवं प्रवृत्तस्य विशुद्धचेतसः तद्धर्म एवात्मरुचिः प्रजायते तत्रान्वहं कृष्णकथाः प्रकायताम् अनुग्रहेणाशृणवं मनोहराः ता श्रद्धयामि अनुपदं विशृण्वतः प्रियश्रवस्यङ्गममाभवत् रुचिः तस्मिंस्तथा लब्धरुचेर्महामुनि प्रियश्रवस्य स्खलिता मतिर्मम ययागमेतत् सदसत्स्वमायया पश्येमयि ब्रह्मणि कल्पितं परे इत्थं शरत्प्रावृषिकावृतो हरेः विशृण्वतो मेनुसवं यशोमलं सङ्कीर्त्यमानं मुनिभिर्महात्मभिः भक्तिः प्रवृत्तात्मरजस्तमोपहा तस्यैव मे अनुरक्तस्य परिश्रितस्य हतेन सह श्रद्दधानस्य बालस्य धान्तस्यानुचरस्य च ज्ञानं गुह्यतमं यत्तत् साक्षात् भगवतोदितम् अन्ववोचन् गमिष्यन्तः कृपया दीनवत्सलाः येनैवाहं भगवतो वासुदेवस्य वेदसः मायानुभावम् अविदं येन गच्छन्ति तत्पदम् एतत् संसूचितं ब्रह्मन् तापत्रयचिकित्सितं यदीश्वरे भगवती कर्म ब्रह्मणि भावितम् आमयो यश्च भूतानां जायते येन सुव्रत तदेव ह्यामयं द्रव्यं न पुनाति चिकित्सितम् एवं नृणां क्रियायोगाः सर्वे संसृतिहेतवः तयेवात्मविनाशाय कल्पन्ते कल्पिताः परे यद्धत्र क्रियते कर्म भगवत्परितोषणं ज्ञानं यत्तदधीनं हि भक्तियोगसमन्वितं
कुर्वाणा यत्र कर्माणि बहवच्चिक्ष्या सकृते गृह्णन्ति गुणनामानि कृष्णस्यानुस्मरन्ति च नमो भगवते तुभ्यं वासुदेवाय धीमहि प्रद्युम्नाय निरुद्धाय नमः सङ्कर्षणाय च इति मूर्त्यभिधानेन मन्त्रमूर्तिममूर्तिकं यजते यज्ञपुरुषं स सम्यग्दर्शनः पुमान् इमं स्वनिगमं ब्रह्मन् अवेद्यमदनुष्ठितम् अदान्मे ज्ञानमैश्वर्यं स्वस्मिन् भावं च केशवः त्वमप्यध प्रश्रुतविश्रुतं विभोः समाप्यते येन विदाम्बुबुत्सितम् आख्याहि दुःखैर्मुहुरर्तितात्मनां सङ्क्लेशनिर्वाणम् उशन्ति नान्यथा इति श्रीमद्भागवतमहापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नारदव्याससंवादे पञ्चमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।